विशेषतः इदानीं द्वितीया विभक्त्यर्थ निरूपणं प्रचलति। कर्तु ईप्सित तमं कर्म इति सूत्रस्य व्याख्यावसरे ईप्सित तमस्य सिद्धिः प्रकृति प्रत्यार्थ योः निरूपणं तस्य सिद्धिः धातुना प्रत्ययेन अस्माभिः निष्पादिता। पूर्वमेव उक्तमासीत् आप धातुः सन प्रत्ययः आप ज्ञाप्रिधामीत ईप्सिति अजादिर्द्वितीयस्य एकाचः प्सा इत्यस्य द्वित्वे कृते तस्य निष्पादनं जातं, चर्चापि जाता। अत्र विशेषतः लघुशब्देन्दुशेखरे यद् अस्माभिः इदानीम् अनुष्ठीयते भवतां पुरतः तत् एकस्यापि वाक्यस्य चर्चा न अस्माभिः परित्यज्यते। यावन्ति वाक्यानि यादृशः ग्रन्थः शेखरे स्थितः, यावान् अंशः शेखरे स्थितः, तत्सर्वम् एकम् एकं वाक्यमुच्चार्य तस्य वाक्यस्य अर्थः अस्माभिः क्रियते, उपस्थाप्यते च। अद्य कर्तुरीप्सित तमं कर्म इति सूत्रार्थः अस्माभिः पूर्वं प्रतिपादितः। अद्य ईप्सित तमम् इति शब्दान्वाख्याने अक्ता प्रत्ययः यः आगतः वर्तमान काले कर्मणि च मतिबुद्धि पूजार्थेभ्यश्चित् सूत्रेण वर्तमाने कर्मणि च अयम् अक्ता प्रत्ययः ईप्स धातोः तस्य अक्ता प्रत्ययस्य विषयेपि नागेश भट्टः विचारयितुम् उपक्रमते। अद्य भवन्तः पुनः शृण्वन्तु। ईप्सित तमम् इत्यत्र तमवर्थम् अग्रे विचारयिष्यते क्रमेण, यद्यपि मया उपपादितं तथापि अग्रे आगमिष्यति। तमवर्थं कर्तृपदस्य प्रयोजनं, समग्रस्य ईप्सित तमम् इत्याकारकस्य प्रथमान्तस्य प्रयोजनं, कर्तृग्रहणस्य प्रयोजनं, अक्ता प्रत्ययोपात्तं यद्यत् अस्ति तस्य प्रयोजनं यथाक्रमं नागेशभट्टः व्यवस्थापयितुम् इदानीं चेष्टते। तत्र ईप्सित तमम् इत्यत्र ईप्स धातोः वर्तमाने च काले अक्ता प्रत्ययः आगतः। यदि अक्ता प्रत्ययेन यः वर्तमानः कालः अस्माभिः बोध्यते सूत्र निर्देशात् सूत्र प्रामाण्यात्, तस्य वर्तमानकालस्य तस्य वर्तमानत्वस्य कुत्र अन्वयः सर्वे विभावयन्तु। ईप्सित तमम् इत्यत्र आप धात्वर्थ संबंधः सनर्थी इच्छा, अक्ता प्रत्यार्थः विषयताश्रयः, तत्रापि वर्तमान कालः, वर्तमान काले अक्ता प्रत्ययस्य विधानात्, अतएव अक्तश्च वर्तमाने इत्यत्र सूत्रेण कर्तृपदात् षष्ठी। तर्हि अक्ता प्रत्ययेन उपात्तम् अक्ता प्रत्ययेन उपस्थापितं यद् वर्तमानत्वं तस्य वर्तमानत्वस्य कुत्र अन्वयः, अन्वयश्चेत् तदा हानि लाभः कः, का च हानिः कश्च लाभः। एतत् सर्वं मनसि कृत्य नागेशभट्टः स्वीयं ग्रन्थम् इदानीम् आरभते। तत्र भवन्तः विचारयन्तु, अक्ता प्रत्ययेन उपात्तं वर्तमानत्वं यदि इच्छायाम् अन्वितं भवति, ईप्स धात्वर्थ घटकीभूता या इच्छा, यस्याः इच्छायाः प्रतिपादनं सन प्रत्ययेन अस्माभिः क्रियते, उक्तमेव सनर्था इच्छा, तस्याम् इच्छायाम् अक्ता प्रत्ययेन उपात्तं वर्तमानत्वम् अन्वितं चेत् तदा सूत्रार्थः कीदृशो भविष्यति। तदा प्रकृत धातु उपात्त प्रधानीभूत व्यापाराश्रया भिन्नः यः आश्रयः तद वृत्तिः व्यापार विशिष्ट फलाश्रयत्व प्रकारिका या वर्तमान काल की इच्छा तद निरूपिता या विषयता तक्षाली च यत्कारकम तत्कर्म संज्ञकम स्यात् एतावान् सूत्रस्य अर्थः आगमिष्यति। यदि अक्ता प्रत्ययेन उपात्तं वर्तमानत्वं सनर्थ इच्छायाम् अन्वितं चेत्। पुनः अहं भवतां पुरतः अर्थं स्मरामि, यतोहि यदि अयम् अर्थः भवतां मनसि भवतां हृदये आगमिष्यति, यद्यपि मन्येऽहं भवन्तः सर्वे विद्वांसः, यत् तथापि यदि आगमिष्यति तदि शेखरोक्तं यद् वाक्यं तस्य वाक्यस्य अवगतिः वाक्यार्थावगतिश्च सम्यक्तया आगमिष्यति, नास्ति कश्चन तत्र संदेहः। पुनः अहम् अर्थम् इदानीम् उपस्थापयामि।
ईप्सित इत्याकारकः यः शब्दः आप धातु निष्पन्न सन प्रत्ययस्य घटितः अप्सा अप्सा अजादेर द्वितीयस्य एकाचस्य प्सा प्सा पकार सकार एवं सकारोत्तरवर्ती अकार एतत् तृतीय वर्णस्य द्वित्वं भवति अजादेः धातोः सत्वात् एतत् सर्वम् आलोच्य ईप्स धातोः यः अक्ता प्रत्ययः तेन अक्ता प्रत्ययेन उपात्तं किं भवति वर्तमानत्वं तस्य वर्तमानत्वस्य अन्वयः इच्छायां तर्हि वर्तमानकालिकी या इच्छा कस्य कर्तुः किं प्रकारिका संबंध प्रकारिका संबंधश्च व्यापार विशिष्ट फलाश्रयत्व रूपा तर्हि कर्तृवृत्ति या इच्छा वर्तमान काल की तन्निरूपिता विषयता शाली तन्निरूपिता या विषयता तक्षाली च जत्कारकम तस्यैव कर्म संज्ञा तदा वर्तमान काली इच्छा निरूपित विषयता शालिनः कर्म संज्ञा तदा भूतकाल की इच्छा निरूपिता विषयता शालिनः कर्म संज्ञा न भविष्यति यदि कर्तुः भूतकाल की इच्छा भविष्यति तन्निरूपित विषयता विशिष्टस्य कर्म संज्ञा न भविष्यति यदि कर्तुः भविष्यत् काल की इच्छा तन्निरूपित विषयता विशिष्टस्य कारकस्य कर्म संज्ञा न भविष्यति यदि इच्छायां वर्तमानत्वम् अन्वितं चेत् केवलं वर्तमान काल कर्तुः वर्तमान काल की या इच्छा संबंध प्रकारिका तन्निरूपित विषयता विशिष्टस्यैव कर्म संज्ञा तदा कटं करोति इति वाक्यस्य कर्म संज्ञा सत्वेपि कटं करोति इति वाक्य घटक कट इत्यस्य कर्मत्व सत्वेपि यतो हि देवदत्तः कटं करोति इति वाक्ये देवदत्तस्य इच्छा देवदत्तवृत्ति इच्छा अयं कटः मदवृत्ति व्यापारजन्य फलाश्रयो भवतु वर्तमाने काले फलाश्रयो भवतु अस्मिन् वर्तमाने काले एतादृशी देवदत्तस्य वर्तमान काल की या इच्छा तादृश इच्छा निरूपिता या विषयता तक्षाली च जत्कारकम कट इत्याकारकम कारकम तस्यैव कटकारकस्य कर्म संज्ञा भविष्यति किंतु यदा देवदत्तस्य एतादृशी इच्छा चेत् अत्र भविष्यत्कालिकः अयं घटः मदवृत्ति व्यापारजन्य फलाश्रयो भवतु भविष्यत्कालिकः कटः मदवृत्ति व्यापारजन्य फलाश्रयो भवतु इति भविष्यत्कालिकी इच्छा देवदत्तस्य तदा भविष्यत्कालिकी या व्यापार विशिष्ट फलाश्रयत्व प्रकारिका इच्छा देवदत्तस्य वर्तते तन्निरूपित विषयता शालिनः कारकस्य कटं करिष्यति इत्येतद् वाक्य घटक कटक कट इत्यस्य कर्म संज्ञा या अनापत्तिः एवञ्च कटं करिष्यति इति वाक्यानापत्तिः इदं वाक्यं न स्यात् यतो हि अत्र देवदत्तस्य इच्छा व्यापार विशिष्ट फलाश्रयत्व प्रकारिका भविष्यत्काल की वर्तते भविष्यत्काले देवदत्तस्य इच्छा अयं भविष्यत्कालिकः कटः मदवृत्ति व्यापारजन्य फलवान् भवतु इत्याकारिका इच्छा चेत् तदा कटं करिष्यति इति वाक्यं न स्यात् कटं कृतवान् इत्याकारकं वाक्यं न स्यात् यतो हि कटस्य कर्म संज्ञा न भविष्यति देवदत्तस्य इच्छा अयं कटः भूतकालिक व्यापारजन्य फलवान् भवतु तर्हि कटं कृतवान् इति वाक्यं न स्यात् कटस्य कर्मत्वनापत्तिः तस्मात् किं करणीयं यत् कटं करोति देवदत्तः गच्छति चैत्रः पचति इत्यादि वर्तमान कालिक्याः इच्छायाः सत्वेपि वर्तमान काल घटित वाक्यानां साधुत्वेपि भूतकालिक भविष्यत्कालिक घटित वाक्यानां कर्म वाक्य घटक पदार्थस्य कर्मत्वनापत्तौ तत्तत् कटं कृतवान् कटं करिष्यति इत्यादि वाक्यानाम् अनापत्तिः तदा किं करणीयम् इति नागेशस्य चिन्ता अतः नागेशः कथयति यत् अक्ता प्रत्ययोपात्तं वर्तमानत्वम् अक्ता प्रत्ययेन उपस्थापितं यद् वर्तमानत्वं तच्च न विवक्षितम् इति नागेशस्य इदं वाक्यम् अहं भवतां पुरतः तदीयं वाक्यम् उपस्थापयामि नागेशभट्टः कथयति अक्ता प्रत्ययोपात्त वर्तमानत्वं न विवक्षितम् अक्ता प्रत्ययोपात्तम् इत्यस्य अर्थः अक्ता प्रत्ययेन उपस्थापितं मतिबुद्धि पूजार्थेभ्यश्च इति सूत्रेण वर्तमाने अक्ता प्रत्यये सति अक्ता प्रत्ययेन उपस्थापितं च यद्वर्तमानत्वं तच्च अत्र विवक्षितं नास्ति कुत्र कर्मसंज्ञायाः प्रवृत्तौ कर्मसंज्ञायाः प्रवृत्तिः यम् उद्दिश्य भवति तदीयोद्देशतावच्छेदके ईप्सितम् उद्दिश्य कर्मसंज्ञा भवति अतः ईप्सित पदार्थीय
विशेषणीभूत इच्छायां कर्म संज्ञायाः यदुद्देश्यं तदी उद्देश्यतावच्छेद की भूतायाम इच्छायां वर्तमानत्वं तत्र विवक्षितं नास्ति। तत्र वर्तमान अविवक्षितत्वात् वर्तमानत्वस्य तत्र अन्वयः नास्ति। अतः चैत्रस्य कर्तुः वर्तमान काल की इच्छा वा स्यात् संबंध प्रकारिका, भूतकाल की इच्छा वा स्यात् संबंध प्रकारिका, भविष्यत् काल की इच्छा वा स्यात् संबंध प्रकारिका, सर्वत्रापि इच्छा निरूपित विषयता विशिष्टस्य कारकस्य कर्म संज्ञा भविष्यति। एतावता कटं करोति, कटं कृतवान्, कटं करिष्यति त्रिष्वपि स्थलेषु कर्म संज्ञायां संजातायां तेषां वाक्यानां साधुत्वं भविष्यति। यदि कर्म पदार्थ कर्म संज्ञोद्देश्यतावच्छेदक कुक्षौ वर्तमानत्वं यदि विवक्षितं नो चेत् अविवक्षितत्वात् वर्तमानत्वस्य इच्छायाम् अनन्वयः इति चेत् तदा सर्वाणि वाक्यानि साधूनि भविष्यन्ति इति नागेशस्य हार्दम्। अतएव नागेशः कथयति अत्र सूत्रे अक्ता प्रत्ययोपात्तं वर्तमानत्वं न विवक्षितं तेन अविवक्षितस्य फलं किमस्ति तेन अविवक्षितम् इति प्रतिपादनेन कटं कृतवान् कटं करिष्यति इत्यादि सिद्धिः इति नागेशस्य इदं वाक्यं। तर्हि कटं करिष्यति इत्याकारकम् अपि वाक्यं भविष्यति, कटं कृतवान् इत्याकारकम् अपि वाक्यं भविष्यति। यतोहि अक्ता प्रत्ययरूपस्थापितं यद् वर्तमानत्वं तद् वर्तमानत्वम् इदानीं सूत्र कर्तुरीप्सितं कर्मिति सूत्रवाक्यार्थबोध बोधे उद्देश्यतया प्रविष्टः यः पदार्थः तस्मिन् पदार्थे पदार्थावच्छेदके वा तत्र वर्तमानत्वस्य अन्वयः तत्र विवक्षितः नास्ति। किञ्च विभावयन्तु भवन्तः एकस्यां सभायाम् अहं संस्मरणं श्रावयामि। कदाचित् कस्मिंश्चित् काले काश्याम् एकस्यां सभायाम् अयं प्रश्नः आगतः आसीत्। कैश्चित् विद्वद्भिः एतावान् प्रश्नः उपस्थापितः यद् नागेशभट्टः यद् वदति अक्ता प्रत्ययोपात्तं वर्तमानत्वं न विवक्षितम् इति नागेशस्य सिद्धान्तस्माभिः अङ्गीक्रियते। यथा तस्यादितः उदात्तं उदात्तम अर्धह्रस्वम् इत्यत्र ह्रस्वग्रहणम् अतन्त्रम् अविवक्षितं तथैव एतदि एतावान् सिद्धान्तस्माभिः अङ्गीक्रियते नागेशस्य। अत्र यद्वर्तमानत्वं विवक्षितं नास्ति वाक्यार्थबोधे तदा एवं नागेश सिद्धान्तं गृहीत्वा तस्यां सभायां तैः विद्वद्भिः अयं प्रश्नः उपस्थापितः यत् वर्तमानत्वाविवक्षायाम् अक्तश्च वर्तमाने सूत्रेण कर्तुः इत्यत्र षष्ठी कथम् आगमिष्यति। यदि वर्तमानत्वं न विवक्षितं तदा कर्तुरीप्सितमं कर्मिति सूत्रे कर्तृशब्दात् अक्तश्च वर्तमाने इति सूत्रेण षष्ठी कथम् आगमिष्यति, कथम् अत्र वर्तमानत्वं विवक्षितं नास्ति इति काश्याम् एतावान् प्रश्नः कैश्चित् विद्वद्भिः कृतः आसीत्। तस्यां सभायाम् अहं विलम्बेन गतवान्। अहम् स्मरामि तस्यां सभायां विभागीय कार्यवशात् विलम्बो जातः, अतः विलम्बेन तस्यां सभायाम् अहं गतवान्। तस्मिन् काले सम्भूय विद्वांसश्चर्चां कुर्वन्ति स्म। मयापि श्रुतं गुरुचरणानां सन्निधौ अहं तिष्ठनासम्। मया पृष्टः यत् कस्य चर्चा अत्र सभायां चलति। तदा गुरुचरणैः उक्तं कर्तुरीप्सितमं कर्मिति सूत्रे अक्ता प्रत्ययोपात्तस्य वर्तमानत्वस्य अविवक्षिते अक्तश्च वर्तमाने सूत्रं कथं प्रवृत्तं भविष्यति। एतावान् प्रश्नः अस्मिन् विचारे अस्मिन् सन्दर्भे इयं सभा प्रचलति। तदा तस्मिन् काले अहमपि उक्तवान् तस्यां सभायां यत् अहमपि वक्तुम् इच्छामि इति मया तत्र तस्यां सभायाम् उक्तं। तदानीम् उत्तरं किं मया दत्तं तद् उत्तरम् अहं श्रावयामि, यस्य उत्तरस्य प्रशंसा तस्मिन् काले सर्वेपि विद्वांसः कृतवन्तः। मया उक्तं यत् अक्तश्च वर्तमाने सूत्रस्य कः अर्थः। यत् वर्तमानत्वाविवक्षायां कर्तुरीप्सितमं कर्मिति सूत्रे वर्तमानत्वाविवक्षायाम् इदं सूत्रं न प्रवर्तते इति तस्य सूत्रस्य अर्थः कः अक्तस्य वर्तमाने सूत्रस्य। यदि तस्य सूत्रस्य अयम् अर्थः स्यात् वर्तमानत्वे सति कर्तरि षष्ठी तदा एतस्य सूत्रस्य प्रवृत्तिर्न भविष्यति। शृण्वन्तु भवन्तः। यदि
अक्तश्च वर्तमाने इति सूत्रस्य अयम् अर्थः स्यात्। वर्तमानत्वे सति, वर्तमानत्वे बोधव्ये, वर्तमानत्वं बोधनीये, कर्तरि षष्ठी स्यात्। यदि एवं भूतः अक्तश्च वर्तमाने इति सूत्रस्य यदि अर्थः कदाचित् विवक्षितश्चेत् स्यात् तदा मन्येऽहं कर्तृपदात् षष्ठी नागमिष्यति। किन्तु मया उत्तरितम् अक्तश्च वर्तमाने सूत्रस्य न एतादृशः अर्थः, एतावान् अर्थः एव नास्ति। तदा विद्वांसः पृच्छन्ति स्म कः अर्थः तस्य सूत्रस्य। मया उपस्थापितं तस्मिन् काले अहं सामान्ये महाविद्यालये अध्यापकः आसम्। प्रतिदिनं 12 वर्षं यावत् विश्वनाथस्य भगवतः अन्नपूर्णायाः दर्शनं मया अकारि, कदाचिदपि व्यवधानं न जातमासीत्। मया विश्वनाथं प्रणम्य तस्मिन् काले अक्तश्च वर्तमाने सूत्रस्य अर्थः कृतः। इदानीं तम् अर्थं श्रावयामि, सावधानेन भवन्तः शृण्वन्तु। तस्य सूत्रस्य अयम् अर्थः नास्ति यद् वर्तमाने सति षष्ठी स्यात् कर्तरि, अपि तु तस्य सूत्रस्य अर्थः वर्तमानत्व शक्तिमतः अक्तस्य योगे वर्तमानत्वार्थ निरूपिता या शक्तिः अक्ता प्रत्यये तादृशे तत्शक्तिमतः अक्तस्य योगे। यद्यपि वर्तमानत्वम् अविवक्षितं किन्तु वर्तमानत्वार्थ निरूपिता शक्तिः अक्ता प्रत्यये तु अस्ति एव। शक्तिः इदानीं न तावत् व्यमुष्टा वर्तते, शक्तिः इदानीं मोषिता न वर्तते। शक्तेः मोषः नास्ति, शक्तेः इदानीं मोषः नास्ति। मोषशब्दः गुरुचरणैः उक्तमासीत्। यत् शक्तिः मोषः, शक्तेर्मोषः नास्ति। अतः वर्तमानत्वार्थ निरूपित शक्तिमतः अक्तस्य योगस्तु अस्ति एव। सूत्रे कर्तुरीप्सितमम् इति सूत्रजन्य वाक्यार्थबोधे ईप्सित पदजन्य वाक्यार्थ पदार्थ शाब्दबोधे वर्तमानत्वाविवक्षायामपि अक्तस्य शक्तिः वर्तमाने तु अस्त्येव। केवलं शक्त्या तदर्थः नागच्छति, तस्य अर्थस्य शाब्दबोधे मोषः। तात्पर्यवशात् वक्तुस्तात्पर्यवशात् लक्ष्या सिद्धिदोषवशात् इदानीं शाब्दबोधे तस्य मोषः। शक्तिस्तु वर्तते एव वर्तमानत्वे अर्थे। अतः वर्तमानत्वार्थ निरूपित शक्तिमतः अक्तस्य योगः अत्र वर्तते। तस्य योगस्य सत्वात् षष्ठी अत्र भविष्यति। अतएव एतादृश सूत्रार्थकरणादेव अक्तस्य वर्तमाने सूत्रस्य प्रवृत्तिः एवञ्च कर्तुरीप्सितमं कर्मित्यत्र षष्ठी सिद्धा न काचित् क्षतिः। एतावन्तं सूत्रार्थं सम्पाद्य तस्यां सभायां तस्या शङ्कायाः तस्य सन्देहस्य निराकरणम् अस्माभिः कृतम्। एवञ्च सर्वैरपि विद्वद्भिः एवम् अङ्गीकृतं यत् समीचीनम् इदानीं वर्तमानत्वाविवक्षायां सत्यामपि वर्तमानत्वार्थ निरूपिता शक्तिमतः अक्तस्य योगस्तु अस्त्येव। अतः षष्ठी भवति न क्षतिः इत्युत्तरम्। इदम् उत्तरं यद्यपि नागेश ग्रन्थे शेखरे नैव लिखितं किन्तु यथा परम्परं भवतां पुरतः मया उपस्थापितम्। एवञ्च षष्ठी सत्त्वे न काचित् क्षतिः। अतएव नागेशभट्टः एतत् सर्वं तात्पर्यं मनसि कृत्य नागेशभट्टः लिखति यत् वर्तमानत्वम् अविवक्षितम् अक्ता प्रत्ययोपात्तम् अतएव कटं कृतवान् कटं करिष्यति इत्यादौ न दोषः, असिद्धिरूपः दोषः नास्ति। एतावता सूत्रार्थकरणे एतादृशार्थकरणे यत् प्रकृतधातु उपात्त प्रधानीभूत व्यापाराश्रय वृत्ति या व्यापाराश्रया भिन्न आश्रय वृत्ति व्यापार विशिष्ट फलाश्रयत्व प्रकारिका या इच्छा सा च इच्छा सामान्या न वर्तमानत्व विशिष्टा। अतः सामान्या या इच्छा तन्निरूपित विषयता शालीन कारकस्य कर्म संज्ञा वैशिष्ट्यं स्ववाचक धातुवच्च वाच्यत्व स्वप्रयोज्यत्व एतदुभय संबंधेन एतादृशार्थकरणे सूत्रस्य एतादृश वृत्तौ स्वीकृतायां वा एतादृशार्थ स्वीकरणे वा न काचित् क्षतिः न कुत्रचित् दोषः। एवञ्च अत्र इदानीं पुनः तावद् नागेशभट्टः कथयति कर्तुरीप्सितमं कर्म इति सूत्रे कारकं कर्म संज्ञकं स्यात् इति परममूले सिद्धान्तकौमुद्याम् आगतं। तत् प्रतीकम् उद्धृत्य कर्तुः क्रियया आप्तुम् इष्टतमं कारकं कर्म संज्ञकं स्यात्, कारकं कर्म संज्ञकं स्यात् इत्याकारकं प्रतीकं गृहीत्वा नागेशभट्टः लिखति इति कारकं कर्म संज्ञकं स्यात् इति कारकं कुतः लब्धं? कर्तुः क्रियया
क्रियायाः लाभः कथं करणाकांक्षया केन आप्तुमिति जिज्ञासायां कर्तृपदार्थ विशेषणीभूत व्यापारेण व्यापारेण इत्यस्य अर्थः क्रियया प्रत्यासत्ति न्यायेन क्रियया इति लब्धं प्रत्यासत्ति न्यायेन एवंच कर्म संज्ञकम कर्म इति सूत्रे उक्तमेव कर्तु इति उक्तमेव किंतु कारकम सूत्रे नोक्तम तर्हि वृत्तौ कारकम इति कथम आगतम इति प्रश्नः नागेशस्य मनसि आगतः जम प्रश्नम आदाय उत्तरेति नागेशः कारके इति प्रथमार्थे सौत्री सप्तमी इति नागेशीयं वाक्यम नागेशः कथयति कारके इति सौत्री सप्तमी प्रथमा कथम प्रथमार्थे सौत्री सप्तमी सौत्री सूत्रे स्थिता सूत्रे भवा या सप्तमी सा सौत्री तरी सौत्री सप्तमी प्रथमार्थे तरी कारके इत्यस्य कारकम इति संज्ञाधिकारः प्रथमान्तं कारकम इत्याकारकम संज्ञाधिकारः अधिकारो नाम उत्तरोत्तर विधिशास्त्रेषु विनियोगः न स्वदेशे वाक्यार्थबोधः तस्य अधिकार सूत्रस्य लक्ष्य संस्कारकः स्वार्थबोधको वा तर्हि अधिकार सूत्रस्य तत्र वाक्यार्थबोधः नास्ति किंतु विधिसूत्रे तस्य विनियोगः अतः कारकम इत्याकारकम यत् प्रथमान्तं संज्ञाधिकारः तस्य विधिसूत्रे कर्म संज्ञा विधायके सूत्रे विनियोगः यदि विनियोगः तदा प्रथमान्तं कारकम कर्तुरीप्सिततमं कर्मिति सूत्रे उपलब्धं भवति अतएव वृत्तौ परम मूले सिद्धांत कौमुद्यां दीक्षितः तावत् ब्रूते कर्तुः क्रिया आप्तुम इष्टतमं कारकम इति ब्रूते दीक्षितः कारकम सौत्रे सप्तमी किंतु कारकम कर्म संज्ञकम स्यात् कारकम सत्कर्म संज्ञकम स्यात् शेखरे आगतम कारकम सत्कर्म संज्ञकम स्यात् कारकम सत्कर्म संज्ञकम तरी संज्ञा द्वयी अत्र वर्तते वृत्तौ द्वयोः संज्ञयोः प्रवेशः एका संज्ञा कारक संज्ञा एका संज्ञा च कर्म संज्ञा यदि उभयोः संज्ञयोः प्रवेशः वृत्तौ जातः सूत्रार्थे जातः तर्हि एकस्य संज्ञिनः एकस्यैव संज्ञिनः युगपत् एक कालावच्छेदेन एकस्यैव संज्ञिनः संज्ञाद्वयं कथं भविष्यति कारक संज्ञापि तस्य तस्मिन् काले कर्म संज्ञापि तस्य तस्मिन् काले तर्हि युगपत् एक कालावच्छेदेन उभयोः संज्ञयोः समावेशः कथं भविष्यति इति प्रश्नः नागेशस्य आसीत् यस्य चर्चा महती प्रौढमनोरमायामपि वर्तते यस्य सरलानुवादः अस्माभिः प्रौढमनोरमा कारकप्रकरणस्य यथा प्रयासम् अस्माभिः अनुवादः कृतः तत्र दृष्टान्ततया तत्र दीक्षितः मूले वदति दृष्टान्ततया दृष्टान्तं ददाति ध्रुवम् अपाये अपादानं यथा तत्सूत्रे कारकम् इत्यस्य अधिकारः गच्छति अपाये यद् तत्र योग विभागः क्रियते ध्रुवम् अपाये इत्येको योगः अपादाने इति द्वितीयो योगः तर्हि ध्रुवम् अपाये इत्यस्य अर्थः अपाये यद् ध्रुवं तत् कारकं स्यात् पुनः उक्तं च कारकम् अपादान संज्ञकं स्यात् योग विभागद्वारा युगपत् एक कालावच्छेदेन उभयोः संज्ञयोः समावेशः फलमपि द्वयोः संज्ञयोः अग्रे आगमिष्यति इति दृष्टान्तमुद्रया दीक्षितः तत्र उभयोः संज्ञयोः समावेश रीतिः दीक्षितस्तत्र सिद्ध प्रौढमनोरमायां तावत् रीतिः प्रदर्शिता दीक्षितेन तत्र अत्र नागेशभट्टः किं कथयति यदि कारकं सत् कर्म संज्ञकं स्यात् संज्ञाद्वयी वर्तते कारक संज्ञा एका कर्म संज्ञा एका तदा कर्तुः ईप्सिततमम् इति कारक संज्ञं स्यात् उक्तं च कारकं कर्तुः ईप्सिततमं यत् कारकं कारकं क्रियाजनकं यत् क्रियाजनकं तत् कर्म संज्ञकं स्यात् अत्रापि एवं रीत्या योग विभाग मुद्रया उभयोः संज्ञयोः समावेशं प्रदर्शयितुम् इच्छति नागेशः अतः कथयति कारकं चेत् संज्ञा तर्हि अस्याः संज्ञायाः कारक संज्ञायाः संज्ञिकः यतो हि संज्ञिनं विना संज्ञायाः अनौचित्यं यदि संज्ञी न स्यात् तर्हि संज्ञायाः सर्वथा अनौचित्यं भवति अतः एतस्य कारकस्य
आहोसित एतस्याः कारक संज्ञायाः संगी कः इति जिज्ञासायां नागेशभट्टः मूले कथयति संगिनः महासंज्ञया आक्षिप्तम् यतो हि कारकमिति संज्ञायाः अधिकारः यदि संज्ञायाः अधिकारः तर्हि संगी नास्ति संगिनं विना संज्ञा अनुपपन्ना यदि संगिनं विना संज्ञा अनुपपन्ना तर्हि संगी कः तदा नागेशः कथयति संज्ञया संगी आक्षिप्यते अतएव कथयति संज्ञया आक्षिप्तम किम क्रियाजनकत्व रूपम संगी स्वरूपम तर्हि संगिनः क्रियाजनकत्वं तु क्रियाजनकम इत्याकारकम संगी स्वरूपम महासंज्ञया कारक इति महासंज्ञया आक्षिप्तम इति नागेशस्य वाक्यं शृणु इदानीं ध्यानं देयं नागेशः कथयति कारकमिति संज्ञा किमर्थं महती संज्ञा अन्वर्था च इयं संज्ञा यदि अन्वर्था इयं संज्ञा महासंज्ञा यदि महासंज्ञा तर्हि अनया महासंज्ञया किं क्रियते कस्य कारक संज्ञा क्रियते स च संगी कः तदा संज्ञया किम आक्षिप्यते संगी आक्षिप्यते सा च संगी क्रियाजनकत्व रूपम अर्थात यद् यत् क्रियाजनकं तत् कारकं स्यात् क्रियाजनकं कारकं स्यात् तर्हि क्रियाजनकं कारकं भवति तर्हि कारक संज्ञायाः संगी क्रियाजनकम् एवञ्च एतादृशं क्रियाजनकं यत् कारकं तस्यैव कारकस्य कर्म संज्ञा भवति क्रियाजनकं कथं प्रकृत धातु पात्र प्रधानीभूत व्यापाराश्रयेण व्यापार द्वारा व्यापार विशिष्ट फलाश्रयत्वेन इच्छोद्देश्य भूतं यत् क्रियाजनकं तत् कारक संज्ञकं स्यात् तादृशं क्रियाजनकं यत् तत् कर्म संज्ञकं स्यात् तर्हि एकस्यैव कटस्य कर्म संज्ञापि भवति कारक संज्ञापि भवति यथा अस्तम्बे रमः अस्तम्बे इत्यस्य अधिकरण संज्ञापि भवति कारक संज्ञापि भवति अधिकरण संज्ञाया फलं सप्तमी कारक संज्ञाया फलं तत्र पूर्वपद प्रकृति स्वरः तर्हि स्वर सिद्धिः एवं रीत्या महासंज्ञया कारक इति महासंज्ञा क्रियाजनकत्व रूपः संगी आक्षिप्यते एतावता कारक संज्ञायाः संगी क्रियाजनकं यज्जत् क्रियाजनकं तत्तत् कारकं भवति यज्जत् कारकं भवति तत्तत् कर्म संज्ञकं भवति एतावति अर्थस्वीकारे दोषः कुत्र आगमिष्यति नागेशः कथयति नटश्रुतिः नटश्रुतम् अत्रापि श्रवणक्रियाजनकता नटे वर्तते यदि श्रवणक्रियाजनकता अस्ति तदा कारकादत्त श्रुतयोराशिषि इति सूत्रेण क्रियाजनकत्व रूप संगिनः सत्वात् नटे इत्यस्य कारक संज्ञा तदा कारकादत्त श्रुतयो आसित सूत्रेण स्वर प्रवृत्तिः तस्य वारणं कथं भविष्यति एतादृश दोषम् उद्भाव्य अग्रे उत्तरयति यथा ग्रन्थम् अहं भवतां पुरतः पठामि किं लिखति नागेशः कथयति संगिनः क्रियाजनकत्वं तु महासंज्ञया आक्षिप्तम् इति नागेशः लिखति महासंज्ञया कारक संज्ञया क्रियाजनकत्व रूपः संगी ही आक्षिप्यते तर्हि क्रिया यद्यत् क्रियाजनकं तत्तत् कारकं भवति इति एकः पक्षः प्रथमार्थ पक्षे यदा प्रथमार्थे सौत्री सप्तमी किंतु यदा सप्तमी सौत्री नास्ति प्रथमार्थे सौत्री सप्तमी नास्ति क्रिया कारक शब्दः क्रियापरः यदि कारक शब्दः क्रियापरः कर्तृत्व कर्मत्व विपदेशान करोति करोति कर्तृत्व कर्मत्व व्यपदेशान इति व्युत्पत्ते यहाँ कर्तृत्व कर्मत्व व्यपदेश हेतु तदेव कारकम कर्तृत्व कर्मत्व व्यपदेश हेतु कहाँ क्रिया वर्तते यदि क्रिया न स्यात् अयं कर्ता इदं कर्म इति व्यवहारः न स्यात् इति व्यपदेशः न स्यात् तर्हि करोति कर्तृकर्म व्यपदेशान इति व्युत्पत्त्या कारक शब्दः क्रियापरः तत्र प्रथमार्थे सप्तमी नास्ति वैषयिकी सप्तमी वैषयिकी अधिकरणे सप्तमी कारके इति तदा कारकस्य अर्थः क्रिया सप्तम्याः अर्थः विषयत्वं विषयत्वमर्थः विषयता च निरूपितत्व रूपा क्रिया जनकस्य अध्याहारः तत्र जनकस्य अध्याहारः क्रियते क्रिया इत्यत्र क्रियाजन्य तर्हि जन्यया क्रियया तत्र जनकः अध्याह्रियते यदि जनकः अध्याह्रियते तर्हि अध्याहृत जनकतायां क्रियापदार्थस्य निरूपितत्वेन अन्वयः तर्हि क्रिया निरूपितं यज्जनकं तत्कारकं
इति क्रियाकारके इत्यस्य सप्तमी पक्षे यदा वैशिकी सप्तमी तस्मिन् पक्षे अयमर्थः। क्रियायाम इत्यस्य अर्थः क्रिया विषये, क्रिया विषये विषयता निरूपितत्व रूपा। तर्हि निरूपितत्वेन क्रियायाः अन्वयः कुत्र? अध्याहरित जनकत्वे, क्रियानिष्ठ जन्यता निरूपित जनकतावत् यत् तत्कारकम् इति अर्थः भवति। सप्तमी यदा वैशैकी न प्रथमार्थे सौत्री सप्तमी इति पक्षांतरम नागेशः उपस्थापयति। तर्हि प्रथमपक्षे कारके इति प्रथमार्थे सप्तमी तदा कारकम कर्मसंज्ञकम इत्यत्र क्षतिर्नास्ति, तेन कारकम सत्कर्मसंज्ञकम भविष्यति। कर्तुः ईप्सितमं यत् तत्कारकम उक्तञ्च कारकम कर्म, कारकं नाम क्रियाजनकम। कथम कारकम इति संज्ञा, संज्ञया संज्ञिनः संज्ञी आक्षिप्यते, एतावता क्रियाजनकत्वं यत् तत्कारकं भवति इति अर्थः आगच्छति प्रथमान्त पक्षे सौत्री सप्तमी पक्षे। पुनः नागेशः कथयति यद्वा सप्तमी यथा श्रुतैव, नागेशः कथयति सप्तमी यथा श्रुतैव। यथा श्रुतैव इत्यस्य अर्थः प्रथमार्थे सौत्री सप्तमी नास्ति, सप्तम्यर्थे सप्तमी, सप्तम्यर्थेति वैशैकी सप्तमी, अधिकरणे सप्तमी। यदि अधिकरणे सप्तमी तर्हि कारक शब्दस्य कः अर्थः? सप्तम्याः अर्थः कः? तदा कारक शब्दस्य अर्थः क्रिया इति। कथम करोति इत्यस्य अर्थः करोति कर्तृकर्म व्यपदेशान् इति रीत्या भाष्यकृतैः उत्पादितं। भाष्ये पक्षद्वयं मया पूर्वं कथितम् आसीत्। भाष्ये पक्षद्वयं प्रथमार्थ सप्तमी पक्षः, सप्तम्यर्थ सप्तमी पक्षः। इदानीं सप्तम्यर्थ सप्तमी पक्षमाश्रित्य नागेशः यद्वा इति पक्षान्तरम् उपन्यस्यति। तदा यथा श्रुतैव सप्तमी कारक शब्दः क्रियापरः करोति कर्म व्यपदेशान् इति व्युत्पत्तेः सत्वात् इति नागेशस्य इदं वाक्यं। नागेशीयं वाक्यं भवन्तः शृण्वन्तु। यद्वा सप्तमी यथा श्रुतैव, यथा श्रुतैव इति वैशैकी सप्तमी अधिकरणे सप्तमी। एवञ्च शब्दः क्रियापरः कथं करोति कर्तृकर्म व्यपदेशान् इति व्युत्पत्तेः। तर्हि करोति शब्दस्य करोति इति कर्तृकर्म व्यपदेशान् इति व्युत्पत्त्या कर्तृकर्मत्व व्यपदेशं करोति। कः व्यपदेशं करोति? क्रिया करोति। अतः कारक शब्दः क्रियापरः। सप्तमी च विषयता, विषयत्वं निरूपितत्व रूपं। तदा अग्रे कथयति जनकम् इति अध्याहारः विषयत्वं सप्तम्यर्थः। कीदृशी शैली नागेशस्य? सुस्पष्टं निरूपयति। सः कथयति अत्र करोति इति कर्म व्यपदेशान्, कारक शब्दः क्रियापरः, जनकम् इति अध्याहारः विषयत्वं सप्तम्यर्थः। जनकस्य अध्याहारः क्रियते यतो हि जन्या क्रिया जन्या जनकं विना अनुपपन्ना, येन यद् विना नानु अनुपपद्यते तद्द्वारा तस्य अध्याहारः। अतः जनकं विना जन्यस्य अनुपपन्नता, अतः जन्येन जनकस्य अध्याहारः। तर्हि जनकस्य अध्याहारः क्रियते। एतावता जनके जनकैकदेशे जनकतायां सप्तम्यर्थ निरूपितत्व संसर्गेण यदा विभक्त्यर्थः संसर्गः इति वादिमते, विभक्त्यर्थः संसर्गः। अतः सप्तम्यर्थः विषयत्वं विषयता च निरूपितत्व रूपा। अतः निरूपितत्व विषय विभक्त्यर्थः संसर्गतयो भाषते। अतः निरूपितत्व संसर्गेण कारकस्य मने क्रियायाः जनक पदा आक्षिप्त जनक पदार्थैक देश जनकतायाम् अन्वयः। एवञ्च क्रिया निरूपिता या जनकता तदवत् कारकं भवति। अर्थात क्रियानिष्ठ जन्यता निरूपित जनकतावत्वं कारकत्वम् इति पक्षे आगच्छति। सप्तमी पक्षे कारक शब्दः क्रियापरः इत्यस्मिन् पक्षे इति विषयत्वं सप्तम्यर्थः। यदि कारके इत्यस्य अयमेव अर्थः क्रियानिष्ठ जन्यता निरूपित जनकतावत्वम् अथवा प्रथमार्थ सप्तमी इत्यत्र कारक संज्ञाधिकारः। या संज्ञा सा संज्ञिनं विना अनुत्पन्ना, अतः महासंज्ञया संज्ञा आक्षिप्यते। संज्ञी च क्रियाजनकत्व रूपः, क्रियाजनकं यज्जत् कारक संज्ञकम् इति उभयत्रापि प्रथमार्थ पक्ष सप्तम्यर्थ पक्षद्वयेपि कुत्र दोषः? नटश्रुतिः नटश्रवणम् इत्यत्र दोषः। अतएव नागेशः कथयति कारकग्रहणे च कुत्स्वरितत्व प्रतिज्ञया तदधिकारोक्तं षट्कम् एव तेन नटश्रवणम् इत्यादौ न कृदुत्तर प्रकृतिस्वर रूप दोषः।
इदानीं शृण्वन्तु भवन्तः यदि कारक शब्देन क्रियाजनकम एव अंगीक्रियते तदा नटश्रवणम इत्यत्रापि नटः गीतद्वारा श्रवणक्रियायाः जनकः नटः न हि द्वारिणः अन्यथा सिद्धत्वम् इति सिद्धान्तानुसारं नटस्य क्रियाजनकत्वम् आगतं तर्हि नट कारकं विद्यते अतः कारकादत्त श्रुतयोरासित सूत्रेण नटश्रवणं नटश्रुतिः इत्यादौ कृदुत्तरपद प्रकृतिस्वरः प्राप्तः तस्य स्वरस्य निवारणं कथं भविष्यति यदि क्रियाजनकं कारकं भविष्यति तदा कथयति नागेशभट्टः इदानीं प्रतिपादयति यत् कारकादत्त श्रुतयोराशिषि यत् कृदुत्तर प्रकृतिस्वर विधायकं यत् सूत्रं तत् सूत्र घटकीभूतं यत् कारकं तत् कारकं स्वर्यते नागेशः कथयति तत् कारकं स्वर्यते स्वर्यते इत्यस्य अर्थः स्वरित चिह्नेन आलिङ्ग्यते स्वरित चिह्नः आसज्यते शृण्वन्तु कारकादत्त श्रुतयोरासित एतद् सूत्र घटक यः कारक शब्दः सः स्वर्यते स्वर्यते इत्यस्य अर्थः स्वरित चिह्न आसज्यते स्वरित चिह्न प्रदीयते तर्हि स्वरित चिह्न युक्तः कारक शब्दः तर्हि स्वरितेन किं भविष्यति यदि स्वरित लिंग लिंगितः स्वरित लिंगालिंगितम् इदं कारकपदं स्वरितेन आलिंगितः यदि कारक शब्दः तर्हि अनेन स्वरितेन किं भविष्यति तदा कथयति यदि स्वरित लिंगेन आलिंगितः अयं शब्दः तदा स्वरितं दृष्ट्वा स्वरितेन अधिकारः इदं सूत्रम् आगमिष्यति स्वरितेन अधिकारः भवद्भिः स्मर्यते परिभाषा प्रकरणे सिद्धान्तकौमुद्याः तत्र स्वरितेन अधिकारः इति सूत्रमा स्वरितत्व युक्तं तत् अधिकृतं वेदितव्यम् एतत् सर्वम् आगच्छति तस्मिन् सूत्रे महान् विचारः तत्र न गच्छामि यतोहि विषयान्तरं भविष्यति अतः स्वरितेन अधिकारः सूत्रस्य प्रवृत्तिः कारकादत्त श्रुतयोरासित सूत्र घटक कारके भवति तदा किं भविष्यति स्वरितेन युक्तः यतः इदं पदं तस्मात् अधिकृतं किमपि अधिकं कार्यं कर्तव्यं यदि अधिकृतं कारकमिति अधिकृतं स्वरितेन युक्तत्वात् स्वरितेन अधिकारः सूत्रस्य प्रवृत्तेः सत्वात् तर्हि अधिकृतमिति रीत्या किं करणीयं अधिकृतेन इति शब्देन अधिकारोक्तमेव कारकं ग्राह्यं यत् अधिकारोक्तं कारकेति अधिकारोक्तं कारकाधिकारः यत्र यत्र गच्छति कारकाधिकारः कर्तुः सूत्रे गच्छति कर्तुरीप्सितमम करणे गच्छति कर्तुकरणयोस्तृतीय करणसंज्ञायां साधकतमं करणं स्वतंत्रः कर्ता साधकतमं करणं कर्तुरीप्सितमं कर्म ध्रुवपायपादानम् एवं संप्रदान कर्मणाय विप्रदिशा संप्रदानम् आधारोधिकरणम् एतेषु स्थलेषु कारकेधिकारः तर्हि कारकाधिकारोक्त षट्कं कारकं ग्राह्यम् इति स्वरितेन युक्तिवशात् स्वरितेन युक्तता वर्तते तस्मादेव कारणेन स्वरितेन अधिकारः सूत्रस्य प्रवृत्तौ अधिकं किमपि कार्यं करणीयम् अधिकारोक्तमेव ग्राह्यं कारक शब्देन तर्हि अधिकारोक्तं षट्कं कारकं कर्ता कर्म करण अधिकरण संप्रदान अपादान इति षट्कमेव कारकम् अधिकारोक्तं ग्राह्यं नटश्रुतं नटश्रवणम् इत्यत्र कर्ता कर्म करण अधिकरण षट्सु मध्येषु किमपि कारकं नास्ति अतः कारकादत्त श्रुतयोरासिति एतस्य सूत्रस्य प्रवृत्तिः न भविष्यति अतएव नागेश भट्टः कथयति कि नटश्रवणं स्वरित कारकग्रहणे च कारकादत्त श्रुतयोरासित इत्यस्मिन् सूत्रे कारकग्रहणे स्वरितत्व प्रतिज्ञा भवति अतः तदधिकारोक्त कर्त्रादि षट्कं कर्ता कर्म करण अधिकरण संप्रदाने एतद् रूपं षट्कं ग्राह्यं तेन नटश्रवणम् इत्यादौ कारकादत्त श्रुतयोः सूत्रेण कारकपदेन षट्कम् अत्र नास्ति न नटश्रवणम् इत्यत्र नटस्य श्रवणं नटश्रवणं न कर्तृकारकं न कर्मकारकं न करणकारकं अतः कर्म संज्ञामुपजीव्य षष्ठी नागता करण संज्ञामुपजीव्य षष्ठी नागता अतः षट्कोक्त कारकस्य भावात् न कृदुत्तर पूर्वपद प्रकृतिस्वरः अतः कृदुत्तर पूर्वपद प्रकृतिस्वरः रूपः दोषः नटश्रवणम् इत्यादौ नास्ति एवंच यदि कारकस्य कर्म संज्ञा कारकस्य अधिकरण संज्ञा कारकस्य पादान संज्ञा उभयोः संज्ञयोः षण्णां संज्ञानां कारक संज्ञया सह समावेशः क्रियते युगपते कालावच्छेदेन तदा ग्रामे भाषा इत्यादौ थाथा स्वर सिद्धि ग्रामे भाषा अत्र भाषक्रिया निरूपित अधिकरणत्वं ग्रामे अधिकरण संज्ञाया प्रयोजनं सप्तमी कारक संज्ञाया प्रयोजनं थाथा स्वर सिद्धि थाथा नाम कम थाथा पद घटितम एकम सूत्रम स्वर विधायकेषु
तत्सूत्रेण थाथासुर सिद्धि इति अन्यत्र उद्योतादो विस्तरः इति नागेशेन महता प्रयासेन एवं भूतम व्याख्यानं कृतं यत् कारकाधिकोर अधिकारोक्तं षट्कमेव कारकंग्राह्यं नट श्रवणमित्यादो न दोषाः एवं च कारक विषय सौत्री सप्तमी आहोषित वैषयिकी सप्तमी एतत् सर्वं वर्तमानत्व विषये च महती चर्चा नागेश भट्टेन कृता यथा संभवं भवतां पुरतः शेखर ग्रंथस्य यद् हार्दं यत् तात्पर्यं मया उपस्थापितं काश्यां यद् अनुभूतं तद् मया उपस्थापितम् अत्रैव अहं विरमामि सर्वान् प्रणम्य धन्यवादाः नमस्काराः।